इदानीं स्वीय अनितर साधारणेन भाषणेन अस्मान् उद्बोधयन्तो धन्यांश्च कुर्वन्तो इति अस्माकं मुख्यातिथिवर्याः कुलपतिवर्याः सम्प्रार्थ्यन्ते। अन्तरायतिमिरोपशान्तये शान्तपावनमचिन्त्य वैभवं तं नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः आशासुरासी भवदङ्गवल्ली भासैव दासीकृतदुग्धसिन्धुं मन्दस्मितैर्निन्दितशारदेन्दुं वन्देरविन्दासनसुन्दरित्वां गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अधिमञ्चं विराजमानेभ्यः अस्माकं संस्कृतकलाशालायाः प्राचार्याः डाक्टर् एस् अरुणसुन्दरं महाभागाः तथैव अत्र अस्माकं मध्ये अधिमञ्चमेव भासमानाः सन्ति श्रीमन्तः रमेशमहालिङ्गं महाभागाः तथैव उपमञ्चं विराजमानाः सन्ति अस्माकं सर्वेषामपि मान्याः पूज्याः आचार्याः महामहोपाध्यायाः मणिद्राविडमहाभागाः तथैव आदौ अस्माभिः साकम् उपविश्य अस्मान् सर्वान् अपि अनुगृहीतवन्तः महामहोपाध्यायाः अस्माकं सर्वेषामपि पूजनीयाः तत्र कृष्णमूर्तिशास्त्रिणः अस्माकं सर्वेषामपि मार्गदर्शकाः गुरवश्च ते तेभ्यः तथैव मञ्चे उपमञ्चमपि भासमानाः अन्ये अध्यापकश्रेष्ठाः ये वर्तन्ते तेभ्यः सर्वेभ्यः सविनयं नमामि अहम्। अयं कश्चन विशिष्टः सन्दर्भः विशिष्य ममापि यतः बहुवारम् आगतवान् अत्र। यथा अहं छात्रः आसं यदा तत्र मया पि हेच् डि पदवी प्राप्ता समनन्तरमेव अत्र तत्र उपाधिं प्राप्तुमपि अहम् आगतवान् उद्योगं प्राप्तुम्। अनन्तरं तावत् तदा तदा यदा यदा अत्र समावेशाः आसन् तेषु समावेशेषु कदाचित् तत्र ममापि भाषणं तत्र आहूतमिति कारणेन अहमत्र आगत्य यथामति यद्वक्तव्यं तद्वक्त्वा गतवान्। तथैव अतीते वर्षे अध्यापकानां चयनसन्दर्भे अपि मया अत्र आगतमासीत् सि ए एस् विषये। इदानीं वेषान्तरं धृत्वा पुनः अत्र आगतवान्। तत्सर्वमपि भवतां वात्सल्यप्रभावादेव अत्र विद्यमानज्येष्ठाः ये वर्तन्ते तेषां सर्वेषामपि वात्सल्यप्रभावात् आत्मीयताप्रभावात् एव। अतः सर्वदापि अहम् अधमर्णः अस्मिन् विषये अस्याः कलाशालायाः कृते तथैव अत्र कलाशालायाः ज्येष्ठाः ये वर्तन्ते तेभ्यः सर्वेभ्यः अपि श्रुतं मया तथैव ज्ञातं मया एतस्याः कलाशालायाः विषये अस्माकं प्राचार्याणां मुखात्। पुनः शुकवत् अहं निवेदयिष्यामि अत्र ये ये विषयाः माम् आकृष्टविषयाः वर्तन्ते तान् सर्वान् अपि अहं प्रस्तौमि। अधिकं समयं न स्वीकरोमि। विशिष्य तत्र सप्तदशोत्तर एकशतवर्षात्मक वयसा विराजमाना कलाशाला इयं नाम प्रायशः लोके अयं तत्र व्यवहारः वर्तते सम्प्रदाये यस्य कस्यापि विद्वद्वरस्य सम्माननार्थं
षोडशोत्तर एकशतरूप्यकाणां तत्र समर्पणम् इति किमर्थम् इति चेत् शतं तावत् पूर्णायुर्दाय निरूपणार्थं षोडश किमर्थम् इति चेत् षोडशकलापूर्णः अयं पुरुषः इति वक्तुं तथैव अत्र षोडशोत्तर जीवेम शरदस्यतं नन्दाम शरदस्यतं मोदाम शरदस्यतम् इति तत्र वैदिकं वाक्यं यत् वर्तते तत्र वेदकाले शरदृतोः यादृशं प्राधान्यं वर्तते तादृशं प्राधान्यं वसन्तऋतोः नास्ति अतः एव शरत्कालस्य तादृशी प्रतिभा प्रशंसा च अवर्तत इदानीमपि वर्तते यतः वेदान् विहाय अस्माकं जीवनमेव नास्ति इति कारणात् अस्माकं जीवनं वैदिकमेव अतस्तावत् तत्र षोडशोत्तर एकशतवर्षाणि एवं पुनः षोडशोत्तर एकशतवर्षाणाम् अनन्तरं पूर्णपुरुषत्वं वा तत्र पुरुषशब्दस्य केवलं पुरुषाः स्त्रियः इति धिया न ग्राह्याः पुरुषेते इति पुरुषः जीवः तथैव पुरुषेते परमात्मा अपि अत्र अतः तावत् तत्र अस्य कलाशाला अस्याः कलाशालायाः शरीरे तत्र परमात्मा नित्यं वसत्येव वासुदेवः सः वासनाद् वासुदेवस्य वासितन्ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोस्तुते इति तावत् यथोच्यते तथा तावत् अत्र वासुदेवः नित्यं विलसति इति कारणात् आदावपि तत्र अस्माभिः वासुदेवस्य समर्चनं कृतं डिजिटल् स्टुडियो आरम्भवेलायां वासुदेव एव शारदाम्ब एतयोर्मध्ये अन्तरं नास्ति यथा तैरुच्यते विशिष्टाद्वैतम् अपि तत्र प्रियमेव अस्माकम् अद्वैतं परमप्रियम् एवमेव अन्यत् यत्किमपि वर्तते चेत् तदपि प्रियतममेव कुत्रापि तत्र भेदः नास्ति अतः एवं रीत्या यतः वयं साहित्यिकाः समष्टिसर्वशास्त्राणां साहित्यमिति कथ्यते इति प्रयोगः अतः वयं द्वैतं स्वीकुर्मः अद्वैतं स्वीकुर्मः विशिष्टाद्वैतमपि स्वीकुर्मः भावे अद्वैतिनः व्यवहारे द्वैतिनः वयम् अस्माभिः यद् आर्ज्यते तत्सर्वमपि अस्माकमेव न तु युष्माकम् अतस्तावत् अतः तादृशी स्थितिः यावत्पर्यन्तं वर्तते तावत्पर्यन्तं द्वैतं वर्तते एव इति कारणात् अस्तु तावत् साहित्यिकानां तावत् स्वातन्त्र्यं तत्रैव वर्तते तत्र तर्कस्य अपेक्षा नास्ति केवलं व्यवहारमोदः एव भवेत् साहित्ये तदस्ति चेत् ये मोदमनुभवन्ति ते सहृदयाः समानं हृदयं यस्य सः सहृदयः इति कारणात् अतः एवम् अतः एवं रीत्या प्रस्तूय प्रायशः सप्तदशोत्तर एकशतवर्षात्मकस्य अस्याः तत्र कलाशालायाः विषये तत्र विश्वरूपत्वं कीदृशमिति चेत् तत्र सामान्यविश्वविद्यालयेष्वपि ये तत्र विषयाः न पाठ्यन्ते तादृग्विषयाणाम् उन्नतये तावत् निरन्तरपरिश्रमं कुर्वन्ति अत्रस्थाः विद्वद्वरेण्याः विद्वद्मणयः अतः एवं रीत्या मीमांसा अद्वैतवेदान्तन्यायव्याकरणसाहित्यज्योतिषादिविषयेषु तथैव केषुचित् विश्वविद्यालयेषु इतोपि तावत् पि हेच् डि विषये बोधनमेव नारभ्यते परन्तु अत्र नाम्ना कलाशाला परन्तु विश्वविद्यालयेष्वपि तत्र याः उपाधयः न निरूह्यन्ते पि हेच् डि इत्यादयः अत्र तेषामपि निर्वहणमस्ति इति मुदावः विषयः तथैव तत्र सप्तसप्तत्यधिक ऊनविंशतिशततमे वर्षे तत्र ततः आरभ्य राष्ट्रीयसंस्कृत संस्थानस्य पोषणेन तथैव भारतसर्वकारस्य समर्थनेन च अत्र विनूतनरूपाविष्करणमपि जातमिति तदपि मुदावह विषयः एवमेव तत्र रामायणविषये सन्ध्यावन्दनविषये भागवतविषये एवं रीत्या नानागीताविषये एवं रीत्या वेदान्तविषये च तत्र छैर्स् वर्तन्ते इत्यपि
तत्र एतस्य वैशिष्ट्यस्य तत्र एतत् स्थानस्य वैशिष्ट्यस्य तावत् उदाहरणात्मकमेदं तथैव अद्यतनं डिजिटल् क्याम्पस् मयैव आरभ्यते इति न षड्वर्षेभ्यः वर्तते परन्तु नूतनरूपं समानीयते इति कारणात् अत्रापि मुदावह विषयः किं वा वक्तव्यम् यत्र बहुभिः विश्वविद्यालयैः यादृक् प्रकल्पाः नारब्धाः ते सर्वेपि प्रकल्पाः अत्र विलसन्ति तत्र प्रायशः दशाधिकाः प्रकल्पाः एतैः आविष्कृताः एवं विधस्य तत्र सन्दर्भयुक्तस्य विशेषस्य विशिष्य अत्र शान्ता महान्तो निवसन्ति सन्तः वसन्तवल्लोकहितं चरन्तः तीर्णा स्वयं भीमभवार्णवं जनान् अहेतुना अन्यानपि तारयन्तः इति शङ्करभगवत्पादैः उपदिष्टक्रमेण अत्र एतस्याः संस्थायाः तत्र समारम्भः कैः कृतः इति चेत् श्री वि कृष्णस्वामी अय्यर् महाभागाः तेषां संस्मरणम् अस्माभिः करणीयं किमर्थं करणीयमिति चेत् तत्र स्वयं तीर्त्वा अन्यान् तारयन्ति इतिवत् तत्र ते संस्कृतस्य माहात्म्यं जानन्ति संस्कृतस्य तत्र प्रचारः प्रकाशः सर्वत्र भवेदिति धिया तावत् इमां संस्थां ते स्थापितवन्तः महापुरुषैः तत्र आरब्धः इयं संस्था सर्वदा महत्त्वं प्रकाशयत्येव लोके सर्वत्रापि अतः एतादृशी संस्था इदानीं भासमाना इत्यत्र कारणं किम् इति चेत् मणिद्राविडमहाभागः तथैव अरुणसुन्दरमहाभागः तथैव पूर्वतन तत्र प्राचार्याः सन्ति श्रीकृष्णमूर्तिशास्त्रिणः तादृशाः विद्वद्वरेण्याः नैके सन्ति तेषां सर्वेषां प्रभाववशात् इदानीं विभाति तत्र तथैव भासमाना भविष्यति अचिरादेव इयं विश्वविद्यालयं विश्वविद्यालयोऽपि भवेत् इति तावत् तत्र मम दृढ आशंसनं वर्तते अतः अत्र इमं सन्दर्भं पुरस्कृत्य मां तत्र आहूतवद्भ्यः अस्माकम् आत्मीयेभ्यः तत्र संस्कृतसंस्थाः शतशः भवन्तु सहस्रशः भवन्तु सर्वत्र व्याप्ताः भवन्तु परन्तु संस्कृतपरिवारः एक एव विश्वे सर्वत्रापि अतः अस्मिन् परिवारे अयमपि कश्चन चिक्रोडः अस्ति इति दृष्ट्वा आहूतवन्तः इति कारणात् भवद्भ्यः सर्वेभ्यः अपि सर्वदा अहम् अधमरणो भवामि एतस्मिन् सन्दर्भे मह्यं तत्र प्रायशः अत्र पञ्चसहस्ररूप्यकात्मकं पत्रमेकं दत्तवन्तः मह्यम् एतत् कलाशालायाः उपयोगार्थं तत्र विनियुक्तं चेत् तत्र सम्यक् भवति इति पुनः तेभ्यः एव समर्पयन्नस्मि अहम् अतः एवं रीत्या मां सम्मानितवद्भ्यः माम् आहूतवद्भ्यः भवद्भ्यः सर्वेभ्यः अपि तत्र मम आधमर्ण्यं प्रकटयित्वा विरमामि विस्तरात् अयं विश्वविद्यालयो भवेत् पुनः आगमिष्यामि तदानीमपि महान् धन्यवादः इदानीं कालः अतीतः तथापि मयापि वक्तव्यः एकः विषयः तत्र एतेषां विषये अवश्यं वक्तव्यः अतः ममापि तत्र तिरुपतौ शिक्षाशास्त्र अध्ययनकाले तत्र एतेषां शिष्याः तत्र सामान्यतः विद्यालयेषु छात्राः अध्यापकानां विषये तथा भाषणं न कुर्वन्ति यदि कुर्वन्ति तर्हि तत्र गुणदोषौ मिश्रितौ भवतः तथापि तत्र एतेषां शिष्याः एतेषां विषये एवम् इदानीन्तन तत्र तिरुपतिविश्वविद्यालयस्य कुलपतयः जि एस् आर् कृष्णमूर्तिमहोदयः तेषां विषयेपि प्रतिदिनम् अस्माभिः शिक्षाशास्त्रे वयं पठामः तथापि तत्र साहित्यमधीत ये छात्राः अधीत्य आगताः तैः प्रतिदिनम् एतेषां प्रशंसावचनानि तदा कथयन्ति तच्छ्रुत्वा इदानीमेव तद् अस्माभिः प्रत्यक्षीकृतम् एतेषां भाषणेन अतः तेषां कृते नमस्कारपूर्वकम् अहं धन्यवादान् निवेदयामि इदानीं